श्री शनि वज्र पंजर कवचम्। ओम अस्य श्री शनैश्चर वज्र पंजर कवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः। श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः ऋष्यादिन्यासः। श्री कश्यप ऋषये नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे। श्री शनैश्चर देवतायै नमः हृदि। श्री शनैश्चर प्रीत्यर्थे जपे विनियोगाय नमः सर्वांगे। ध्यानम् नीलांबरो नीलवपुः किरीटी गृधस्थितस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्यात् वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरिरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठस्य मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पातु वसितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। उरु ममान्तकः पातु यमो जानुयुगं तथा। पादो मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गुपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौर्यनिर्मितं पुरा द्वादशाष्टम जन्मस्थ दोषान्नाशयते सदा। जन्म लग्न स्थितान् दोषान् सर्वान् नाशयते प्रभुः। श्री राहु कवचम्। ओम अस्य श्री राहु कवच स्तोत्र मंत्रस्य चंद्रमा ऋषिः अनुष्टुप् छन्दः। राम बीजं नमः शक्तिः स्वाहा कीलकं राहुकृत पीडा निवारणार्थे धनधान्य आयुरारोग्य आदि समृद्धि प्राप्त्यर्थे जपे विनियोगः। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं संहिकेयं करालास्यं लोकानामभयप्रदं। नीलांबरः शिरः पातु ललाटं लोकवन्दितः। चक्षुषी पातु मे राहु श्रोत्रे त्वर्धशरीरवान्। नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम। जिह्वां मे सिंहकासूनुः कण्ठं मे कठिनाङ्घ्रिकः। भुजङ्गेषु भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षस्थलं मन्त्री पातु कुक्षिं विधुन्तुदः
कटिं मे विकटः पातु उरु मे सुरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यः गुल्फो ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्यांगानि मे पातु नीलचन्दनभूषणः राहुरिदं कवचमृद्धिदवस्तुदाम्यो भक्त्या पठन्युदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुरारोग्यमात्मविजयं च हि तत्प्रसादात्। श्रीकेतुकवचम्। ॐ अस्य श्री केतुकवचस्तोत्रमहामन्त्रस्य त्र्यम्बक ऋषिः अनुष्टुप् छन्दः केतुर्देवता कं बीजं नमः शक्तिः केतुरिति कीलकं केतुकृतपीडानिवारणार्थे सर्वरोगनिवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्यसिद्ध्यर्थे केतुप्रसादसिद्ध्यर्थे जपे विनियोगः। केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा राहुं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमुद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुतिमेरक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकां सिंहकासुतः पातु कण्ठं च मे केतुः स्कन्धो पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रह सिंहासनः कटिं पातु मध्यं पातु महासुरः उरु पातु महाशीर्षो जानुनीमेति कोपनः पातु पातु च मे क्रूरः सर्वाङ्गं नरपिङ्गलः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी। श्री शनिवज्रपञ्जरकवचम्। ॐ अस्य श्री शनैश्चरवज्रपञ्जरकवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः। ऋष्यादिन्यासः श्री कश्यप ऋषये नमः शिरसि अनुष्टुप् छन्दसि नमः मुखे श्री शनैश्चर देवतायै नमः हृदि श्री शनैश्चर प्रीत्यर्थे जपे विनियोगाय नमः सर्वांगे। ध्यानं नीलांबरो नीलवपुः किरीटी गृधस्थितस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्यात् वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरिरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठस्य मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता
कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरुममान्तकः पातु यमो जानुयुगं तथा पादो मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गूपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेयनिर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। श्रीराहु कवचम्। ॐ अस्य श्री राहु कवच स्तोत्र मंत्रस्य चंद्रमा ऋषिः अनुष्टुप् छन्दः राम बीजं नमः शक्तिः स्वाहा कीलकं राहुकृत पीडा निवारणार्थे धनधान्य आयुरारोग्य आदि समृद्धि प्राप्त्यर्थे जपे विनियोगः। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं संहिकेयं करालास्यं लोकानामभयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहु श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहकासूनुः कण्ठं मे कठिनाङ्घ्रिकः भुजङ्गेषु भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षस्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु उरुमे सुरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यः गुल्फो ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्याङ्गानि मे पातु नीलचन्दनभूषणः राहुरिदं कवचमृद्धिदवस्तुदाम्यो भक्त्या पठन्युदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुरारोग्यमात्मविजयं च हि तत्प्रसादात्। श्रीकेतुकवचम्। ॐ अस्य श्री केतुकवचस्तोत्रमहामन्त्रस्य त्र्यम्बकऋषिः अनुष्टुप् छन्दः केतुर्देवता कं बीजं नमः शक्तिः केतुरीति कीलकं केतुकृतपीडा निवारणार्थे सर्वरोगनिवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्यसिद्ध्यर्थे केतुप्रसादसिद्ध्यर्थे जपे विनियोगः। केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा राहुं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमुद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुतिमेरक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकां सिंहकासुतः पातु कण्ठं च मे केतुः स्कन्धो पातु ग्रहाधिपः
हस्तो पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रह सिंहासनः कटिं पातु मध्यं पातु महासुरः उरु पातु महाशीर्षो जानुनीमेति कोपनः पातु पातु च मे क्रूरः सर्वांगं नरपिङ्गलः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजय। श्री शनि वज्र पंजर कवचम्। ओम अस्य श्री शनैश्चर वज्र पंजर कवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः ऋष्यादिन्यासः। श्री कश्यप ऋषये नमः शिरसि अनुष्टुप् छन्दसि नमः मुखे श्री शनैश्चर देवतायै नमः हृदि श्री शनैश्चर प्रीत्यर्थे जपे विनियोगाय नमः सर्वांगे ध्यानम्। नीलांबरो नीलवपुः किरीटी गृधस्थितस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्यात् वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरिरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम्। ओम श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठस्य मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा पादो मन्दगतिः पातु सर्वांगं पातु पिप्पलः अङ्गुपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौर्येयन्निर्मितं पुरा द्वादशाष्टम जन्मस्थ दोषान्नाशयते सदा जन्म लग्न स्थितान् दोषान् सर्वान् नाशयते प्रभुः। श्री राहु कवचम्। ओम अस्य श्री राहु कवच स्तोत्र मंत्रस्य चंद्रमा ऋषिः अनुष्टुप् छन्दः राम बीजं नमः शक्तिः स्वाहा कीलकं राहुकृत पीडा निवारणार्थे धन धान्य आयुरारोग्य आदि समृद्धि प्राप्त्यर्थे जपे विनियोगः। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं संहिकेयं करालास्यं लोकानामभयप्रदं
नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहु श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहकासूनुः कण्ठं मे कठिनाङ्घ्रिकः भुजङ्गेषु भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षस्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु उरुमे सुरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यः गुल्फोग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्याङ्गानि मे पातु नीलचन्दनभूषणः राहुरिदं कवचमृद्धिदवस्तुदाम्यो भक्त्या पठन्युदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुरारोग्यमात्मविजयं च हि तत्प्रसादात्। श्रीकेतुकवचम्। ॐ अस्य श्री केतुकवचस्तोत्रमहामन्त्रस्य त्र्यम्बक ऋषिः अनुष्टुप् छन्दः केतुर्देवता कं बीजं नमः शक्तिः केतुरीति कीलकं केतुकृतपीडानिवारणार्थे सर्वरोगनिवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्यसिद्ध्यर्थे केतुप्रसादसिद्ध्यर्थे जपे विनियोगः। केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा राहुं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमुद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुतिमेरक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकां सिंहकासुतः पातु कण्ठं च मे केतुः स्कन्धो पातु ग्रहाधिपः हस्तो पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रह सिंहासनः कटिं पातु मध्यं पातु महासुरः उरु पातु महाशीर्षो जानुनीमेति कोपनः पातु पातु च मे क्रूरः सर्वाङ्गं नरपिङ्गलः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजय। श्री शनिवज्रपञ्जरकवचम्। ॐ अस्य श्री शनैश्चरवज्रपञ्जरकवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः। ऋष्यादिन्यासः श्री कश्यप ऋषये नमः शिरसि अनुष्टुप् छन्दसि नमः मुखे श्री शनैश्चर देवतायै नमः हृदि श्री शनैश्चर प्रीत्यर्थे जपे विनियोगाय नमः सर्वांगे। ध्यानं नीलाम्बरो नीलवपुः किरीटी गृधस्थितस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्यात् वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरिरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं
सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठस्य मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पातु सितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। उरुममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गुपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा। कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे। कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौर्येयन्निर्मितं पुरा। द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। श्रीराहुकवचम्। ॐ अस्य श्री राहुकवचस्तोत्रमन्त्रस्य चन्द्रमा ऋषिः अनुष्टुप् छन्दः। रामबीजं नमः शक्तिः स्वाहा कीलकम्। राहुकृत पीडा निवारणार्थे धनधान्य आयुरारोग्य आदि समृद्धि प्राप्त्यर्थे जपे विनियोगः। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं। संहिकेयं करालास्यं लोकानामभयप्रदम्। नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः। चक्षुषी पातु मे राहु श्रोत्रे त्वर्धशरीरवान्। नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम। जिह्वां मे सिंहिकासूनुः कण्ठं मे कठिनाङ्घ्रिकः। भुजङ्गेषु भुजौ पातु नीलमाल्याम्बरः करौ। पातु वक्षस्थलं मन्त्री पातु कुक्षिं विधुन्तुदः। कटिं मे विकटः पातु उरुमे सुरपूजितः। स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यः। गुल्फो ग्रहपतिः पातु पादौ मे भीषणाकृतिः। सर्वाण्याङ्गानि मे पातु नीलचन्दनभूषणः। राहुरिदं कवचमृद्धिदवस्तुदाम्यो भक्त्या पठन्युदिनं नियतः शुचिः सन्। प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुरारोग्यमात्मविजयं च हि तत्प्रसादात्। श्रीकेतुकवचम्। ॐ अस्य श्री केतुकवचस्तोत्रमहामन्त्रस्य त्र्यम्बक ऋषिः अनुष्टुप् छन्दः। केतुर्देवता कं बीजं नमः शक्तिः। केतुरिति कीलकं केतुकृतपीडा निवारणार्थे सर्वरोगनिवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्यसिद्ध्यर्थे केतुप्रसादसिद्ध्यर्थे जपे विनियोगः। केतुं करालवदनं
चित्रवर्णं किरीटिनं प्रणमामि सदा राहुं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमुद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुतिमीरक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकां सिंहकासुतः पातु कण्ठं च मे केतुः स्कन्धो पातु ग्रहाधिपः हस्तो पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रह सिंहासनः कटिं पातु मध्यं पातु महासुरः उरु पातु महाशीर्षो जानुनीमेति कोपनः पातु पातु च मे क्रूरः सर्वाङ्गं नरपिङ्गलः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी श्री शनि वज्र पंजर कवचम् ओम अस्य श्री शनैश्चर वज्र पंजर कवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः ऋष्यादिन्यासः श्री कश्यप ऋषये नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे श्री शनैश्चर देवतायै नमः हृदि श्री शनैश्चर प्रीत्यर्थे जपे विनियोगाय नमः सर्वांगे ध्यानं नीलांबरो नीलवपुः किरीटी गृधस्थितस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्यात् वरदः प्रशान्तः ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरिरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठस्य मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा पादो मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गुपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौर्यनिर्मितं पुरा द्वादशाष्टम जन्मस्थ दोषान्नाशयते सदा जन्म लग्न स्थितान् दोषान् सर्वान् नाशयते प्रभुः श्री राहु कवचम् ओम अस्य श्री
राहु कवच स्तोत्र मंत्रस्य चंद्रमा ऋषिः अनुष्टुप् छंदः राम बीजां नमः शक्तिः स्वाहा कीलकं राहुकृत पीडा निवारणार्थे धन धान्य आयुरारोग्य आदि समृद्धि प्राप्त्यर्थे जपे विनियोगः। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं संहिकेयं करालास्यं लोकानामभयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहु श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहकासूनुः कंठं मे कठिनाङ्घ्रिकः भुजङ्गेषु भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षस्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु उरुमे सुरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यः गुल्फो ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्याङ्गानि मे पातु नीलचन्दनभूषणः राहुरिदं कवचमृद्धिदवस्तुदाम्यो भक्त्या पठन्नुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुरारोग्यमात्मविजयं च हि तत्प्रसादात्। श्रीकेतुकवचम् ॐ अस्य श्री केतुकवचस्तोत्रमहामन्त्रस्य त्र्यम्बक ऋषिः अनुष्टुप् छन्दः केतुर्देवता कं बीजं नमः शक्तिः केतुरीति कीलकं केतुकृत पीडा निवारणार्थे सर्वरोग निवारणार्थे सर्वशत्रु विनाशनार्थे सर्वकार्य सिद्ध्यर्थे केतु प्रसाद सिद्ध्यर्थे जपे विनियोगः। केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा राहुं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमुद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुतिमेरक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकां सिंहकासुतः पातु कण्ठं च मे केतुः स्कन्धो पातु ग्रहाधिपः हस्तो पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रह सिंहासनः कटिं पातु मध्यं पातु महासुरः उरु पातु महाशीर्षु जानुनीमेति कोपनः पातु पातु च मे क्रूरः सर्वाङ्गं नरपिङ्गलः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी भवेत्। श्री शनि वज्र पंजर कवचम् ॐ अस्य श्री शनैश्चर वज्र पंजर कवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः। ऋष्यादिन्यासः श्री कश्यप ऋषये नमः शिरसि अनुष्टुप् छन्दसि नमः मुखे श्री शनैश्चर देवतायै नमः हृदि श्री शनैश्चर प्रीत्यर्थे जपे विनियोगाय नमः सर्वांगे ध्यानं
नीलाम्बरो नीलवपुः किरीटी गृधस्थितस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्यात् वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरिरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठस्य मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु सितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरुममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गुपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौर्येयन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयति प्रभुः। श्रीराहु कवचम्। ॐ अस्य श्री राहु कवच स्तोत्र मंत्रस्य चंद्रमा ऋषिः अनुष्टुप् छन्दः राम बीजं नमः शक्तिः स्वाहा कीलकं राहुकृत पीडा निवारणार्थे धनधान्य आयुरारोग्य आदि समृद्धि प्राप्त्यर्थे जपे विनियोगः। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं संहिकेयं करालास्यं लोकानामभयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहु श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहकासूनुः कंठं मे कठिनाङ्घ्रिकः भुजङ्गेषु भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षस्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु उरुमे सुरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यः गुल्फो ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्याङ्गानि मे पातु नीलचन्दनभूषणः राहुरिदं कवचमृद्धिदवस्तुदाम्यो भक्त्या पठन्युदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुरारोग्यमात्मविजयं च हि तत्प्रसादात्। श्रीकेतुकवचम्। ॐ अस्य श्री
केतुकवचस्तोत्रमहामन्त्रस्य त्र्यम्बकऋषिः अनुष्टुप् छन्दः केतुर्देवता कं बीजं नमः शक्तिः केतुरिति कीलकं केतुकृतपीडानिवारणार्थे सर्वरोगनिवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्यसिद्ध्यर्थे केतुप्रसादसिद्ध्यर्थे जपे विनियोगः केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा राहुं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमुद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुतिमेरक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकां सिंहकासुतः पातु कण्ठं च मे केतुः स्कन्धो पातु ग्रहाधिपः हस्तो पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रह सिंहासनः कटिं पातु मध्यं पातु महासुरः उरु पातु महाशीर्षो जानुनीमेति कोपनः पातु पातु च मे क्रूरः सर्वाङ्गं नरपिङ्गलः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी भवेत्। श्री शनिवज्रपञ्जरकवचम् ॐ अस्य श्री शनैश्चरवज्रपञ्जरकवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः ऋष्यादिन्यासः श्री कश्यप ऋषये नमः शिरसि अनुष्टुप् छन्दसि नमः मुखे श्री शनैश्चर देवतायै नमः हृदि श्री शनैश्चर प्रीत्यर्थे जपे विनियोगाय नमः सर्वांगे ध्यानं नीलांबरो नीलवपुः किरीटी गृधस्थितस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्यात् वरदः प्रशान्तः ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरिरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठस्य मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु सितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा पादो मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गुपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि
सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौर्येयन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयति प्रभुः। श्रीराहु कवचम्। ॐ अस्य श्री राहु कवच स्तोत्र मंत्रस्य चंद्रमा ऋषिः अनुष्टुप् छन्दः राम बीजं नमः शक्तिः स्वाहा कीलकं राहुकृत पीडा निवारणार्थे धनधान्य आयुरारोग्य आदि समृद्धि प्राप्त्यर्थे जपे विनियोगः। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं संहिकेयं करालास्यं लोकानामभयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहु श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहकासूनुः कंठं मे कठिनाङ्घ्रिकः भुजङ्गेषु भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षस्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु उरुमे सुरपूजितः स्वरभानुर्जानुनी पातु जंघे मे पातु जाड्यः गुल्फो ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्याङ्गानि मे पातु नीलचन्दनभूषणः राहुरिदं कवचमृद्धिदवस्तुदाम्यो भक्त्या पठन्युदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुरारोग्यमात्मविजयं च हि तत्प्रसादात्। श्रीकेतुकवचम्। ॐ अस्य श्री केतुकवचस्तोत्रमहामन्त्रस्य त्र्यम्बक ऋषिः अनुष्टुप् छन्दः केतुर्देवता कं बीजं नमः शक्तिः केतुरीति कीलकं केतुकृत पीडा निवारणार्थे सर्वरोग निवारणार्थे सर्वशत्रु विनाशनार्थे सर्वकार्य सिद्ध्यर्थे केतु प्रसाद सिद्ध्यर्थे जपे विनियोगः। केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा राहुं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमुद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुतिमे रक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकां सिंहकासुतः पातु कंठं च मे केतुः स्कन्धो पातु ग्रहाधिपः हस्तो पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रह सिंहासनः कटिं पातु मध्यं पातु महासुरः पुरु पातु महाशीर्षु जानुनीमेति कोपनः पातु पातु च मे क्रूरः सर्वांगं नरपिङ्गलः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी भवेत्। श्री शनि वज्र पंजर कवचम्। ॐ अस्य श्री शनैश्चर वज्र पंजर कवचस्य
कश्यप ऋषिः अनुष्टुप् छन्दः श्री शनैश्वर देवता श्री शनैश्वर प्रीत्यर्थे जपे विनियोगः ऋष्यादिन्यासः श्री कश्यप ऋषये नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे श्री शनैश्वर देवतायै नमः हृदि श्री शनैश्वर प्रीत्यर्थे जपे विनियोगाय नमः सर्वांगे ध्यानम् नीलांबरो नीलवपुः किरीटी गृधस्थितस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्यात् वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरिरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्वर प्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्वरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठस्य मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरुममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गुपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौर्येयन्निर्मितं पुरा द्वादशाष्टम जन्मस्थ दोषान्नाशयते सदा जन्मलग्न स्थितान् दोषान् सर्वान् नाशयति प्रभुः। श्रीराहु कवचम् ॐ अस्य श्री राहु कवच स्तोत्र मंत्रस्य चंद्रमा ऋषिः अनुष्टुप् छन्दः राम बीजं नमः शक्तिः स्वाहा कीलकं राहुकृत पीडा निवारणार्थे धन धान्य आयुरारोग्य आदि समृद्धि प्राप्त्यर्थे जपे विनियोगः। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं संहिकेयं करालास्यं लोकानामभयप्रदं नीलांबरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहु श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहकासूनुः कंठं मे कठिनाङ्घ्रिकः भुजङ्गेषु भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षस्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु उरुमे सुरपूजितः स्वरभानुर्जानुनी पातु
जङ्घे मे पातु जाड्यः गुल्फो ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्याङ्गानि मे पातु नीलचन्दनभूषणः राहुरिदं कवचमृद्धिदवस्तुदाम्यो भक्त्या पठन्युदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुरारोग्यमात्मविजयं च हि तत्प्रसादात्। श्रीकेतुकवचम्। ॐ अस्य श्री केतुकवचस्तोत्रमहामन्त्रस्य त्र्यम्बक ऋषिः अनुष्टुप् छन्दः केतुर्देवता कं बीजं नमः शक्तिः केतुरिति कीलकं केतुकृतपीडानिवारणार्थे सर्वरोगनिवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्यसिद्ध्यर्थे केतुप्रसादसिद्ध्यर्थे जपे विनियोगः। केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा राहुं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमुद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुतिमेरक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकां सिंहकासुतः पातु कण्ठं च मे केतुः स्कन्धो पातु ग्रहाधिपः हस्तो पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रह सिंहासनः कटिं पातु मध्यं पातु महासुरः पुरु पातु महाशीर्षो जानुनीमेति कोपनः पातु पातु च मे क्रूरः सर्वाङ्गं नरपिङ्गलः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी भव। श्री शनिवज्रपञ्जरकवचम्। ॐ अस्य श्री शनैश्चरवज्रपञ्जरकवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः। ऋष्यादिन्यासः श्री कश्यप ऋषये नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे श्री शनैश्चर देवतायै नमः हृदि श्री शनैश्चर प्रीत्यर्थे जपे विनियोगाय नमः सर्वांगे ध्यानं नीलांबरो नीलवपुः किरीटी गृधस्थितस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्यात् वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरिरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठस्य मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा
उरुममान्तकः पातु यमो जानुयुगं तथा पादो मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेयनिर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयति प्रभुः। श्रीराहुकवचम् ॐ अस्य श्री राहुकवचस्तोत्रमन्त्रस्य चन्द्रमा ऋषिः अनुष्टुप् छन्दः रामबीजं नमः शक्तिः स्वाहा कीलकं राहुकृत पीडा निवारणार्थे धनधान्य आयुरारोग्य आदि समृद्धि प्राप्त्यर्थे जपे विनियोगः प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं संहिकेयं करालास्यं लोकानामभयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहु श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहकासूनुः कंठं मे कठिनाङ्घ्रिकः भुजङ्गेषु भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षस्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु उरुमे सुरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यः गुल्फो ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्याङ्गानि मे पातु नीलचन्दनभूषणः राहुरिदं कवचमृद्धिदवस्तुदाम्यो भक्त्या पठन्नुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुरारोग्यमात्मविजयं च हि तत्प्रसादात्। श्रीकेतुकवचम् ॐ अस्य श्री केतुकवचस्तोत्रमहामन्त्रस्य त्र्यम्बक ऋषिः अनुष्टुप् छन्दः केतुर्देवता कं बीजं नमः शक्तिः केतुरीति कीलकं केतुकृत पीडा निवारणार्थे सर्वरोग निवारणार्थे सर्वशत्रु विनाशनार्थे सर्वकार्य सिद्ध्यर्थे केतु प्रसाद सिद्ध्यर्थे जपे विनियोगः केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा राहुं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमुद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुतिमेरक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकां सिंहकासुतः पातु कंठं च मे केतुः स्कन्धो पातु ग्रहाधिपः हस्तो पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रह सिंहासनः कटिं पातु
मध्यम पातु महासुरः पुरु पातु महाशीर्षो जानुनीमेति कोपनः पातु पातु च मे क्रूरः सर्वांगं नरपिङ्गलः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी भवेत्।